रूपत्वात् अथेति न उत्तमे न समास न समये अधमे समय व अधर्मे व पराजय। मिष्टान्नानि याचकेभ्यो बालादिभ्यो वा आदत्वात् भोजने अपि एवं भवति इति लौकिकम् आशंक्यते। अपि स्वीदेति परिवर्जनार्थं संभोज्यान् वृद्ध बालकान् परित्यज्य किमं भुक्त्वा स्वं सम्यक् भोज्याहिते। भोज्या वृद्ध बालकान् इति पाठे भोज्यास्ति संभोज्या वा अथवा आदाव उत्तरे विभागे न्यायेन हस्तः आवृद्ध बालान् वा अन्यदपि जुगुप्सितं पश्चात् जुगुप्सा जनकम् अक्षमं च पश्चात् सोढुम् अशक्य च। मुख्यं कारणम् उपपेक्षते कच्चिदिति हृदयेन हतायते प्रविशति इति हृदय अंतर्यामी अथेति पूर्वव्यावृत्त्यर्थम् आत्मत्वेन बन्धुः रहित तादस्येन विरहित शून्योऽपि अनित्ये मन्यसे आत्मनि गते देहस्थिति नित्यत्वात् अतिशोके अयमेव हेतुः अन्यथा ते न रुकः। अन्यस्यापि अविवेकिनो यादस्य अपि चिंता भवति ततः स्वयमेव हेतुः इत्यर्थः। इति भागवतस्य विना श्री लक्ष्मण भट्ट आत्मज वल्लभविरचितायां प्रथम स्कंदे चतुर्थ अध्याय समाप्त। पंचम अध्याय। एवं चतुर्दश हेतु संभाव्यर्थ विनिश्चयात् कुत कार्य शास्त्र रीत्या मुक्त्वा बोधिति वनति। भार्या भारतो भयतेव सहितो मुक्तिमेवान् पंचदशे महाराज कृष्ण भक्ति इति रुच्यते। प्रेमोद्गम ज्ञानानि जिष्णो राजार्थमाहि एनं दष्टेव राजापि तथैव भूत परम्। प्रथमः एवमिति त्रिभिः। एवं कृष्ण अर्जुनो नाना शंकास्पदं रूपं विकल्पितो अपि न शक्नोति सम्बन्धः। कृष्णस्य भगवतः सखी स्मरणेव व्याकुलिति एतद्वारा वा भगवान् एतान् हम उपसंहर्तुम् आगतेति कृष्णपदप्रयोगः। अतएव कृष्णशक्य अन्यथा तथैव गमनम् उचितं स्यात्। अर्जुनेन आन्विता सर्व इति च भगवद्वाक्ये अपि तथैव गमनम् उचितं स्यात्। अर्जुनस्य तेज शोकस्य अयुक्त स्यात्। अतएव कृष्ण एव अर्जुनेन समाविष्ट समागत इति युधिष्ठिरमुक्तिरुचिता। नाना शंकायां पुरोक्तानाम् आस्पदं रूपं प्रति विकल्पित रूपमेव अर्जुन इति वा प्रतिभासितुं न शक्नोति वा सम्बन्धः। कृष्णस्य यो विश्लेष विशेषेण क्लेशो वा तेन कर्षित क्षीणः अनुत्तरे दष्ट उपायोक्त शोकेन शोषं प्राप्नुवन् ऋत सरोजं वदन् सरोजं च यस्य अतएव हतप्रभ अंतस्तापि बहिः कान्तेन नासदस्नात्। उत्तर ध्यानयोर योगपद उपस्थितावपि तमेव ध्यायन् उत्तरं वक्तुं न शक्नोति तदेतु विभुः। उत्तर अपेक्षा ध्यान विषयस्य समर्थत्वात् शोक सहकृतं ज्ञानं जायते इति शोकं दूरीकरोति इत्यः कृष्णेति। शोकस्तु स्मरण हेतुक इति स्मरणेन विद्यमाने शोक निवृत्ति अशक्य। तथापि तादृश धर्म विशिष्टं भगवन्तं तेभ्यो धर्मेभ्यो पृथक्कृत्य परधर्मेण सह संयोज्य शोक दूरीकरणात् कृच्छेनेति उक्तम्। शुचः शोकाश्रूणि अभ्यन्तरा समागच्छन्ति तदेव स्तम्भितानि नेत्रो समागतानि तु प्राणिनाम् आमृज्य आसमन्तात् पृष्ट्वा। एवं कृते पूर्वोक्त धर्म योजनात् गतकाल सहितं परोक्ष शब्दवाच्य अर्जुनस्य अन्तः प्रविष्ट इत्यः परोक्षेणेति। अक्षरात् परपरोक्ष स इच्छेव पूर्व इंद्रिय गोचर स्वकीयम् तेनैव अपहृतम् इति तेज आसानिध्ये सर्वम् अपहरणेन सर्वनाशश्च स्वयंवरश्च मुख्य आरम्भे तदा हि सर्वं मिलन्ति। ननु परब्रह्म रूपस्य भगवतः समाश्रये कथं प्राणिनाम् हम अनिष्टकरणं तथा स्मरदुर्मनामिति। स्मरणेन दुष्टो मदोऽर्थम् अतः तेषां तेजोहरणेन दोषरूपं च हरणाद् उपकारेव तेषां कृतम्। खल्वेति राग्नसम्मति अभिहतस्येति ज्ञातो अभिहतश्च धनुषो अपि संजयकरणं जातं तदा उक्तं संजयकृतनेति। चकारात् इन्द्रप्रस्थस्थानं सत्त्वमिष सत्त्वेन उपकारमः
यत् सन्निधे धावति च सत्वमितकाय इंद्रस्य वनमिति तम विजित्य सभा राजसूय सभा यत दुर्योधन मोह खांडव वने स्थितस्य मयस्य प्राणरक्षकनाथ स्वप्राण परिवर्तन रूपम सर्वमायामयम अद्भुतम शिल्प रचना रूपम च कार्यम दत्तवान्। विश्वकर्मा शिल्पमे जानति मयस्तु मायामपि अत्रापि तयं प्राप्तं दान सामर्थ्यं घाण्डिवादि इंद्रादि तेज सभां च ततः तत् अपकारो जातीत्यः दिग्भ्यो हरन्ति ते अदृश्य बलिं पूजाम् उपटन करूपं द्रव्यं यद् तेजसेति विगत श्लोको मध्य अधिक सोऽपि व्याख्यायते यस्य भगवत तेजसा नृपशिरो अग्निम नृपशिरस्तु अग्निम यस्य जरासंधस्य तव मखार्थ महन आर्यो मम ज्येष्ठ भ्राता भीमः तव अनुज गजायुत सत्ववीर्यम अयुक्त नागधनैर्बलौ तेन च जरासंधेन हरुता बंधा गृहीता प्रमथनाथाय मखाय महाभैरेव बलि निमित्तम ये राजा तेन वा मोचिता यस्मात् ते मोचिता तस्मात् ते अध्वरे बलिं नयत् आनीतवन्तः अहमिति भीमोऽपि भगवत सान्निध्यात् श्लोक उक्तं फलं प्राप्तवान् इत्यर्थः। तमो मिश्र सत्वेन उपकारमः पत्न्यां तवेति रजसा जातस्य तमसा नासूचित तथापि सत्वेन तस्य अपकार कर्तुं स्त्रीभिः दत्तः तथा करणे तु अधिमखेति। राजसूय मध्ये महाअभिषेक प्रस्तावे यजमान पत्न्यो क्लुप्तो अयं महान अभिषेक तेनेव श्लाघिष्टं सर्वसभासु स्तुत्यं चारु मनोहरं च वेदलोकयोः उत्कृष्टं यत्कबरं तद् कीतवैव वञ्चकैव द्रुतैव अपणितमपि प्रणतमारोप्य भीष्मादि स्थितं सभायां प्राप्त प्रागट्याय यही स्पष्टं तस्त्रियो हतेश विमुक्त क्लेशाकृता हत ईशो यो भर्ता तेन भर्ता मृत भर्ता विमुक्ता केशायास ननु भगवत एवं करणे को हेतु तथा विकीर्ण पदयो पतिता अश्रुमुखा इति दुष्ट स्पर्शेन दोष संबंधा च तन्निराकरणार्थं गाढ़ भक्ति हृदयेन हा नाथ द्वारका वासिनमिति रूपेण स्वर्णेन च तदानीम एव च उपस्थित तस्य भगवत अन्येषां महापातकी एत्वाद द्रौपदी मात्र प्रत्यक्षस्य पदयो दुष्ट स्पष्टं कबरं विकीर्ण्य पतिता या अश्रुमुखी तस्य तदानीम भगवान् द्वारकात् समागत्य तस्य अग्रे स्थितः सापि तं दृष्ट्वा यस्य पादेव पतिता अश्रुनिवर्तयत् अतएव या त्वरया द्रौपदी त्राण इति वाक्यं संगच्छति एवं गुप्ततयापि सर्वथा सर्वं कार्यं करोति इति अवगन्तव्यम्। रजो मिश्र तमसा या उपकार कृत तमः यो जुगोपेति। एवं आख्यायिका कदाचित् दुर्वासा अमावास्या उपवासी पाणादिवसे सर्वदैत्य प्रार्थनया दुर्योधन गृहे गतः तेन च आतिथ्येन संतोषितो अयुक्त शिष्य सहित वरम मनुष्य इत्यः तथा भगवता व्यामोहितो दुर्योधनः सहसा पाण्डूनां नाशं प्रार्थयितुम् अशक्य इति मन्यमानो व्याजेन प्रार्थयिष्यामि इति निश्चिन्त्य यथा अस्मद्गृहे समागतं शिष्यैः च तथैव अस्मद्ज्येष्ठ भ्रातृ युधिष्ठिरस्य गृहे गन्तव्यम्। परं द्रौपदी भोजन अन्तरम् अन्यथा सा खेदं प्राप्स्यति